ममाग्निः ममान्तरिक्षमरुगोपमस्तु मह्यं वादः पवतां कामे अस्मिन् मयि देवात्र विनमाय चन्दां मय्याधीरस्तु मयि देवहूतिः देव्या होतारावनिषन्तपूर्वे रिष्टास्याम तनुवासु वीराः मह्यं यजन्तु ममयानि हव्याकूजस्तद्या मनसो मे अस्तु एनो मानिगाः कृतमच्छनाहं विश्वे देवासो अधिभोजदामे दैवे सर्वेरुणः कृणोति विश्वे देवासयः वीरयध्वो माहास्महे प्रजयामादनोभिर्मारधावद्विषदे सोमराजन् अग्निर्मन्यं प्रतिनुदन्वरस्तादद्वो गोपाः परिवाहिनस्त्वम् प्रत्यञ्जो यन्तु निगुतः पुनस्ते महिषां चित्तं प्रबुधा विनेशतु धाता धातृणा भुवनस्य यस्पतिर्देवगुं सवितारमभिमादिशाहम् इमं यज्ञमस्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यध्वात् पुरुव्यजानो महिषः सर्मयगं सदस्मिन् भवे पुरुहोतः पुरुक्षु प्रजायै हर्यस्व मृडयेन्द्रमानो रीरिषो मापराधाः येन सपत्नामुदये भवत्विन्द्राग्निभ्यामोपादामहेदान् बलवोरुद्रादित्या उपरि स्पृशं मोघ्रं नेतारमहिराजमग्रन् अर्वाञ्चमिन्द्रममतो हवामहे योगो चित्तनदस्वदित्यः इमन्नो यज्ञं विहवेजुःस्वास्य कुर्मो हरिवो मेधिनन्त्वा इति स्वस्ति वाचनं पठित्वा देवीं वाचमजनयन्त देवास्तां विश्वरूपा पदवो वदन्ति स्थाना मन्त्रेषु मोर्जन्दुहानाधेनुर्वास्मानपदुष्टुदयितु अयं मुहूर्तः सुमुहूर्तोऽस्तु सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु नमः सदस्पतये नमः सखेनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रदसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो भक्तेभ्यो ब्राह्मणेभ्यो नमः नमस्कारं कुर्यात् अशेषे परिषद् भगवत्पादमूले मया समर्पिताम् इमां सौवर्णीं दक्षिणां यत्किञ्चिदपि यथोक्ता दक्षिणामवस्वीकृत्य अत्रोपविष्टानां एतेषां भगवद्भागवताचार्याणां दिव्यसन्निधौ विज्ञापनं मया क्रियते क्रियमाणं विज्ञापनम् अवधारणे श्रूयता अस्य श्री श्रीनिवासस्वामिनः श्रीभुलिलादेव्योत्साह कल्याणमहोत्सवाख्यं कर्म कर्तुं तदादौ शुद्ध्यर्थं हृद्यर्थम् अभ्युदयार्थं चेभिः श्रीवैष्णवे महाजनैः सह भगवत्पुण्याः वदनं करिष्ये क्षणाराधनं करिष्ये तदङ्गपात्रासाधनं च करिष्ये